या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मां शैलपुत्रीरूपेण संस्थिता
या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी शरभूतेषु मा शैलपुत्रीरूपेण संस्थिता
तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी